यस्मान्न ऋते किं चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमसो जैनेदं भूतं भुवनं भविष्यत् परिगृहीत ममृतेन सर्वं जैन यस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामजजुगुखे यस्मिन् प्रतिष्ठिता रथानाभाविवारः यस्मिन् जितगु सर्वमतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारथिरश्वान् जन्मनुख्यान्नीयते भीषुर्भिर्वाजिन इव यद प्रतिष्ठं जदजिरं जविपुरुगः सहस्राक्षः सहस्रपातस भूमिगुं सर्वतश्रुता ततिष्ठदशं पुरुगु ऐवेदकं सर्वं यद्भूतं यजभाव्यं माहुतामृतशेषानो जदन्नेनातिरोहति एतावान् महिमातो जायाश्च पुरुगः पादोष विश्वभूतानि त्रिपादशामृतं दिवि त्रिपादूर्ध्व उदेत् पुरुगः पाद्योसेहा भवत् पुनः ततो विक्रामशानशने अपि।